Hare Krishna, everyone. I will be reciting this second part of Narada Bhakti Sutra from Sutra number 31 onwards up to Sutra 60. I commence, all of you listen attentively. Sutra 31. राजग्रह भोजन आदिषु तथा एव दृष्टत्वात् 32 न तेन राजपरितोषक्षुधा क्षान्ति वा 33 तस्मात् सा एव ग्राह्या मुमुक्षुभिः 34 तस्या साधनानि गायन्ति आचार्याः 35 तत्तु विषयत्यागात् संगत्यागात् च 36 अव्यावृत्त भजनात् 37 लोके अपि भगवत् गुणश्रवण कीर्तनात् 38 मुख्यतः तो महत्कृपया एव भगवत् कृपा लेशात्वा 39 महत्संगतु दुर्लभ अगम्य अमोघश्च सूत्र 40 लभ्यते अपि तत्कृपया एव 41 तस्मिन् तज्जने भेद अभावात् 42 तत् एव साध्यताम् 43 दुस्संग सर्वथा एव त्याज्यः 44 काम क्रोध मोह स्मृति भ्रंश बुद्धिनाश सर्वनाश कारणत्वात् 45 तरंगायिता अपि इमे संगात् समुद्रायन्ति 46 कत्तरति मायां यः संगं त्यजति यः महा अनुभावं सेवते निर्मम भवति 47 यः विविक्तस्थानं सेवते यः बन्धम् उन्मूलयति निस्त्रैगुण्य भवति य योगक्षेमं त्यजति 48 यः कर्मफलं त्यजति कर्माणि संन्यस्यति ततः निर्द्वन्द्व भवति 49 यः वेदान् अपि संन्यस्यति केवलम् अविच्छिन्न अनुरागं लभते 50 सत्तरति स लोकान् तारयति 51 further show downwards अनिर्वचनीयं प्रेम स्वरूपम् 52 मूक आस्वादनवत्
53. प्रकाशते क्व अपि पात्रे 54. गुणरहितं कामनारहितं प्रतिक्षणवर्धमानम् अविच्छिन्नं सूक्ष्मतरम् अनुभवरूपम् 55. तत्प्राप्य तत् एव अवलोकयति तत् एव शृणोति तत् एव भाषयति तत् एव चिन्तयति 56. गौणी त्रिधा गुणभेदात् आर्त आदिभेदात्वा 57. उत्तरस्मात् पूर्वा श्रेयया भवति श्रेयाय भवति 58. अन्यस्मात् सौलभ्यं भक्तौ 59. प्रमाण अंतरस्य अनपेक्षत्वात् स्वयं प्रमाणत्वात् 60. शांतिरूपात् परमानंदरूपात् च हरे कृष्ण हरे कृष्ण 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 हरे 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 राम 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 हरे हरे।